శ్రీ కుమార త్రిశతి శత్రుంజయ త్రిశతి. ఓం అస్య శ్రీ కుమార త్రిశతి మహామంత్రస్య మార్కండేయ ఋషిః అనుష్టుప్ ఛందః కుమార షణ్ముఖో దేవత కుమార ఇతి బీజం శాఖ ఇతి శక్తిః విశాఖ ఇతి కీలకం నేజమేష ఇత్యర్గలం కార్తికేయ ఇతి కవచం షణ్ముఖ ఇతి ధ్యానం. ధ్యానం ధ్యాయేత్ షణ్ముఖమిందుకోటిసదృశం రత్నప్రభాశోభితం బాలార్కద్యుతిషట్కిరీటవిలసత్ కేయూరహారాన్వితం కర్ణాలంబితకుండల ప్రవిలసద్గండస్థలాశోభితం కాంచీకంకణకింజినీరవయుతం శృంగారసారోదయం. ధ్యాయేదీప్సితసిద్ధిదం భవసుతం శ్రీద్వాదసాక్షం గుహం ఖేటం కుక్కుటమంకుశం చ వరదం పాసం ధనుశ్చక్రకం వజ్రం శక్తిమసిం చ సోలమభయం దోర్భిర్ధృతం షణ్ముఖం దేవం చిత్రమయూరవాహనగతం చిత్రాంబరాలంకృతం. అరిందమః కుమారశ్చ గుహస్కందో మహాబలः రుద్రప్రియో మహాబాహురాగ్నేయశ్చ మహేశ్వరः రుద్రసుతో గణాధ్యక్షः ఉగ్రబాహుర్గుహాశ్రయः సరజో వీరः ఉగ్రో లోహితాక్షः సులోచనः మయూరవాహనः శ్రేష్ఠः శత్రుజిच्छత్రునాశనः షష్ఠీప్రియ ఉమాపుత్రः కార్తికేయో భయానకः శక్తిపాణిర్మహేశ్వాసో మహాసేనः సనాతనः సుబ్రహ్మణ్యో విశాఖశ్చ బ్రహ్మణ్యో బ్రాహ్మణప్రియः నీజమేషో మహావీరः శాఖో ధూర్తోరణప్రియः చౌరాచార్యో విహర్తా చ స్థవిరः సుమనోహరः ప్రణవో దేవసేనేశో దక్షో దర్పణశోభితः బాలరూపో బ్రహ్మగర్భో భీమో భీమపరాక్రమः శ్రీమన్ శిష్టः శుచిः శీఘ్రः శాశ్వతः శిఖివాహనः బాహులేయో బృహద్బాహుర్బలిష్ఠో బలవాన్ బలి ఏకవీరో మహామాన్యः సుమేధారోగనాశనः రక్తాంబరో మహామాయీ బహురూపో గణేశ్వరः ఇషుహస్తో మహాధన్వి క్రౌంచిభిదఘనాసకः భిక్షాఘనాసకः బాలగ్రహో బృహద్రూపో మహాశక్తిర్మహాద్యుతిः ఉగ్రవీర్యో మహామన్యుः రుచిరో రుద్రసంభవः భద్రశాఖో మహాపుణ్యో మహోత్సాహः కళాధరः నందికేశప్రియో దేవో లలితో లోకనాయకः విద్వత్తమో విరోధిఘ్నో విశోకో వజ్రధారకः శ్రీకరः సుమనాः సూక్ష్మः సుఘోషः సుఖదः సుహృత్ వహ్నిజన్మా హరిద్వర్ణः సేనానీరేవతీప్రియः రత్నార్చీ ధన్యనో వీరో విశిష్టः శుభలక్షణः అర్కపుష్పార్చితः శుద్ధో వృద్ధికా గణసేవితः కుంకుమాంగో మహావేగः కూటస్థः కుక్కుటధ్వజः స్వాహాప్రియో గృహాధ్యక్షः పిశాచగణసేవితः మహోత్తమో మహాముఖ్యः శూరో మహిషమర్దనः వైజయంతి మహావీర్యో దేవసింహో దృఢవ్రతः రత్నాంగధరో దివ్యో రక్తమాల్యానులేపనः దుఃసహో దుర్లభో దీప్తో గజారూఢో మహాతపः యశస్వీ విమలో వాగ్మీ ముఖమండీ సుసేవితः కాంతియుక్తో వషట్కారో మేధావీ మేఖలీ మహాన నేతా నియతకళ్యాణో ధన్యో ధుర్యో ధృతవ్రతः పవిత్రः పుష్టిదः పూర్తిः పింగళः పుష్టివర్ధనः మనోహరో మహాజ్యోతిः ప్రదిష్టో మహిషాంతకः. षण्मुखो हरपुत्रश्च मन्त्रगर्भो वसुप्रदः। वरिष्ठो वरदो वेद्यो विचित्राङ्गो विरोचनः विबुधाग्रचरो वेत्ता विश्वजित् विश्वपालकः। फलदो मतिदो माली मुक्तामालाविभूषणः। मुनिस्तुतो विशालाक्षो नदीसुतश्च वीर्यवान्। शक्रप्रियः सुकेशश्च पुण्यकीर्तिरनामयः। वीरबाहुः सुवीर्यश्च स्वामी बालग्रहान्वितः। रणशूरः सुषेणश्च खट्वाङ्गी खड्गधारकः। रणस्वामी महोपायः श्वेतछत्रः पुरातनः। दानवारिः कृतिकामी शत्रुघ्नो गगनेचरः। सुलभः सिद्धिदः सौम्यः सर्वज्ञः सर्वतोमुखः। असिहस्तो विनीतात्मा सुवीरो विश्वतोमुखः। दण्डायुधि महादण्डः सुकुमारो हिरण्मयः। षाण्मातुरो जितामित्रो जयदः पूतनान्वितः। जनप्रियो महाघोरो जितदैत्यो जयप्रदः। बालपालो गणाधीशो बालरोगनिवारकः। जयी जितेन्द्रियो जैत्रो जगत्पालो जगत्प्रभुः। जैत्ररथः प्रशान्तश्च सर्वजिद्दैत्यसूदनः। शोभनः सुमुखः शान्तः कविः सोमो जिताहवः। मरुत्तमो बृहद्भानुर्बृहत्सेनो बहुप्रदः। सुदृश्यो देवसेनानीः तारकारिर्गुणार्णवः। मातृगुप्तो महाघोषो भवसूनुः कृपाकरः। घोरघुष्यो बृहद्युम्नो धनुर्हस्तः सुवर्धनः। कामप्रदः सुसिप्रश्च बहुकारो महाजवः। गोप्ता त्राता धनुर्धारी मातृचक्रनिवासिनः। षडस्रिसः षडरषट्को द्वादशाक्षो द्विषड्भुजः। षडक्षरः षडर्चिश्च षडङ्गः षडनीकवत्। सर्वः सनत्कुमारश्च सद्यो जातो महामुनिः। रक्तवर्णः शिशुश्चण्डो हेमचूडः सुखप्रदः। सुहेतिरङ्गनाश्लिष्टो मातृकागणसेवितः। भूतपतिर्गतातङ्गो नीलचूडकवाहनः। वचद्भूरुद्रभूश्चैव जगद्भूः ब्रह्मभूः तथा। भुवद्भूर्विश्वभूश्चैव मन्त्रमूर्तिर्महामनुः। वासुदेवप्रियश्चैव प्रह्लादबलसूदनः। क्षेत्रपालो बृहद्वासो बृहद्देवोरिञ्जयः। इति श्रीकुमारत्रिशती समाप्तम्। श्री सुब्रह्मण्य स्तोत्रम्। आदित्य विष्णु विघ्नेश रुद्र ब्रह्म मरुद्गणाः लोकपालाः सर्वदेवाः चराचरमिदं जगत्। सर्वं त्वमेव ब्रह्मैव अजमक्षरमद्वयम् अप्रमेयं महाशान्तम् अचलं निर्विकारकं निरालम्बं निराभासं सत्तामात्रमगोचरम्। एवं त्वां मेधया बुद्ध्या सदा पश्यन्ति सूरयः। एवमज्ञानगाढान्ततमोपहतचेतसः न पश्यन्ति तथा मूढाः सदा दुर्गतिहेतवे। विष्णुवादीनि स्वरूपाणि लीलालोकविडम्बनं कर्तुमुद्यम्य रूपाणि विविधानि भवन्ति च। तत्तदुक्ताः कथाः सम्यक् नित्यसद्गतिप्राप्तये। भक्त्या श्रुत्वा पठित्वा च दृष्ट्या सम्पूज्य श्रद्धया। सर्वान् कामानवाप्नोति भवदा आराधनात् खलु। मम पूजामनुग्राह्य सुप्रसीद भवानघ। चपलं मन्मथवसममर्यादमसूयकं वञ्चकं दुःखजनकं पापिष्ठं पाहि मां प्रभो। सुब्रह्मण्यस्तोत्रमिदं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः।